महोदयः म्यूट् मध्ये अस्ति असि। न श्रूयते। अधुना श्रूयते वा? श्रूयते। आं श्रूयते। क्षम्यतां क्षम्यतां। तर्हि दोषः अभवत्। सर्वेभ्यो मम नमस्काराः। अद्य अस्माकं द्वितीयः पाठः अस्ति। अत्र भवद्भ्यः सर्वेभ्यः हार्दं स्वागतम्। अद्य वयं किं पठामः, किम् अवलोकयामः इति एकवारं दर्शयामि। तदर्थं मम फलकं दर्शयामि। दृश्यते इति अहं मन्ये। अयं द्वितीयः पाठः। उपोद्घातः नाम आरम्भः। ह्यः कानिचन उपकरणानि, कानिचन सहायकानि, अन्तर्जालीयसहायकानि अस्माभिः अवलोकितानि। तेषु सहायकेषु कानिचन अवशिष्टानि सन्ति। आदौ तानि पश्यामः। तदनन्तरं प्रवेशस्य भाषितानां पुनरेकवारं वाचनं, शब्दानां वाचनं, ततः परं वाक्यरचनायाः अभ्यासः करिष्यते इति अद्यतनस्य पाठस्य क्रमः भवति। अस्तु, तर्हि अत्र कानिचन सहायकानि ह्यः अस्माभिः दृष्टानि। तेषु learnsanskritam.blogspot, तदनन्तरं चैप्टर वाइज क्विज़ेस्, अष्टाध्यायी जालस्थानं, तदनन्तरं क्षम्यताम् एकनिमिषम्, अष्टाध्यायी जालस्थानं, संस्कृतकोशः, तत्र कोशद्वयम् अस्ति, अहम् एकमेव दर्शितवान्। तदनन्तरं यदि प्रवेशस्य पुनरभ्यासः कर्तव्यः चेत् सम्पूर्णः पाठः अस्मिन् जालस्थाने मुद्रितः अस्ति। अस्माभिः 20,100 20,100 दृश्यानि 120 दृश्यानि अपि यूट्यूब मध्ये यानि प्रकाशितानि तेषां दृश्यानाम् आवलिः लिस्ट अपि अस्माभिः ह्यः दृष्टा। अधुना संस्कृत भाषया संभाषणं लेखनं च कर्तव्यं चेत् अस्माकं पदज्ञानं भवतु। प्रतिपदार्थं किञ्चन विशिष्टं पदं भवति। अतः अस्माकं पदज्ञानं क्रमेण वर्धताम्। तदर्थम् अहम् एतत् दर्शयामि। How to increase the vocabulary of Sanskritam. अत्र कोशवर्धिनी, संस्कृतकोशः नाम यत्र पदानां संग्रहः अस्ति। अत्र 15 दृश्याणि सन्ति, 15 वीडियोस्। प्रतिदृश्यं प्रायः 20 वा 30 पदानि अत्र स्थापितानि वर्गशः। प्रथमे दृश्ये देववाचकशब्दाः, द्वितीये दृश्ये शिक्षण संबद्धानि वस्तूनि, तृतीये दृश्ये पूजा संबद्धानि वस्तूनि, चतुर्थे गृह उपयोगी वस्तूनि, पंचमे फलपुष्पाणि, षष्ठे शाकानि, सप्तमे मृगाः, अष्टमे खेचराः जलचराः। खेचराः इत्यस्य कः अर्थः? खेचराः किमपि ज्ञायते वा? खेचराः जलचराः इत्यस्य कः अर्थः? कोऽपि पशुः मेघना वदतु। कोऽपि पशवः वा? आमां साधु साधु। शरत् महोदयः भवान् किमपि वदति? Which lives on the earth. साधु। जल नाम जलम, चरः चरति, moves about,
चर् इति धातुः चरति चरतः चरन्ति यथा गच्छति गच्छतः गच्छन्ति तथैव चरति चरतः चरन्ति जले चरन्ति moves about in the water जलचराः खम् तत्र कवर्गस्य द्वितीयम् अक्षरं ख खम् खम् इत्युक्ते आकाशः अतः खेचराः नाम आकाशे चरन्ति आकाशे गमनं कुर्वन्ति पक्षिणः ये आकाशे गमनं कुर्वन्ति ते खगाः खेचराः इति पदैः व्यवह्रियन्ते सो खेचराः which moves about in आकाशः जलचराः which moves about in जलम् एवं खेचराः जलचराः इति अपरः विषयः अत्र नवमे उद्योगिनः इत्युक्ते वृत्तयः प्रोफेशन्स् तस्मिन् विषये अपि अत्र पदानां संग्रहः कृतः तदनन्तरं गृह उपयोगीनि वस्तूनि पुनरेकवारं तदनन्तरं यातायात साधनानि यात आयात गमन आगमन साधनानि इत्युक्ते वाहनानि तत्र विमानं वा भवतु लोकयानं वा भवतु तेषां विषये अत्र पदानि तदनन्तरं प्रकृतिः इत्युक्ते निसर्गः नेचर् मानव देह अंगानि यानि अंगानि शरीरस्य भवन्ति तानि सम्बद्धानि पदानि त्रयोदशे चतुर्दशे आभरणानि पुनश्च आयुधानि तानि पदानि पुनश्च क्रियापदानि पञ्चदशे इत्थम् अत्र 15 दृश्याणि सन्ति यदा यदा भवन्तः अवकाशं प्राप्नुवन्ति तदा तदा एकैकं दृश्यं नाम वीडियो एकैकं दृश्यं दृष्ट्वा भवन्तः संस्कृतपदानां ज्ञानं संस्कृतशब्दानां ज्ञानं प्राप्नुवन्तु तदा अस्माकं पदसम्पत्तिः वोकाबुलरी पदसम्पत्तिः तदा अस्माकं पदसम्पत्तिः वर्धते our Sanskrit vocabulary will increase. So this is a very good collection of 15 nice videos with test at the end of each video, which is like a self-test. It is very engaging. It is gamified, which is useful for increasing our Sanskrit vocabulary. So that was the 8th playlist that I wanted to show you. अस्तु इदानीम् अहं पदानि जानामि किन्तु कथं पदानां वाक्येषु प्रयोगः कर्तव्यः how do I use these words in sentences तदर्थमपि सहायकानि अपेक्षितानि. So for this I am now introducing you to the 9th playlist नवमं तदत्र पुनः दर्शयामि. संस्कृत भाषाभ्यासः अत्र लिखितम् अस्ति संस्कृत भाषाभ्यासः इति. अत्रापि बहूनि सन्ति 88 वीडियोस् 88 अष्ट 8 अशीतिः 80 88 अष्ट प्लस अशीतिः अष्टाशीतिः 88 दृश्यानि सन्ति अत्र आवल्याम् अस्याम् आवल्याम्. तत्र व्याकरणविषयः अनन्तरं कदाचित् द्रष्टव्यः. फ्रॉम द नंबर 19 भवन्तः द्रष्टुम् अर्हन्ति 19 20 21 इति. पदानां परिचयः कति विधानि पदानि सन्ति संस्कृतभाषायां. माहेश्वराणि सूत्राणि इति कश्चन प्रसिद्धः विषयः पाणिनि व्याकरणे तस्मिन् विषये किञ्चित् ज्ञानम्. उपसर्गाः इति भवद्भिः श्रुताः अभि परि प्र नी एवं उपसर्गाः सन्ति. एकः प्रश्नः अत्र कति उपसर्गाः सन्ति संस्कृतभाषायां कति हाउ मेनी कति उपसर्गाः 20 उपसर्गाः सन्ति. 20 नाम 20 उपसर्गाः सन्ति वा? 20
विंशति विंशतिः अन्यः कोऽपि वदति वा केवलं 20 उपसर्गाः सन्ति वा इतोपि अधिकाः उपसर्गाः सन्ति वा 21 महोदय 21 अस्तु अन्यत् किमपि उत्तरं कति उपसर्गाः सन्ति संस्कृतभाषायाम् अहं साधु उत्तरं न प्राप्तवान् अतः पुनः पृच्छामि कति उपसर्गाः सन्ति संस्कृतभाषायाम् 20 इति एकः उक्तवान् तदनन्तरं 21 इति उत्तरं श्रुतवान् किन्तु साधु उत्तरम् अस्ति 22 अस्माकं प्रवेशपुस्तके पेज नंबर 126 प्रवेशपुस्तके पेज नंबर 126 22 उपसर्गाः सन्ति संस्कृतभाषायां तेषां विषये अत्र उत्तमः परिचयः प्राप्यते अनुस्वारलेखनं क्रीडा अस्ति अत्र इत्युक्ते अत्र आचार्यः प्रश्नान् पृच्छति पुनः उत्तरं वक्तुम् अवसरं ददाति तस्यां कालावधौ अस्माभिः उत्तरं वक्तव्यं तदनन्तरम् अंकान् ददाति आचार्यः व्यञ्जनाक्षराणि स्वर अक्षर आधारित पदानि यथा वयं A for apple B for banana इति प्राथमिक विद्यालये वयं अपठाम तद्वत् तत्र अ for अमरः अ for अगः आ for आकाशः आ आपणः इति स्वर अक्षराणि आश्रित्य पदानि एवमत्र व्यञ्जन अक्षराणि आधारितानि पदानि बालपाठः एवं भाषा सोपानानि कानि मुख्य सोपानानि आश्रयणीयानि भाषा ज्ञान प्राप्त्यर्थं तदनन्तरं विभक्ति विषये प्रथमा द्वितीया तृतीया चतुर्थी पंचमी षष्ठी सप्तमी पुनः सप्तानामपि विभक्तीनां प्रयोगेण वाक्यरचनायाः अभ्यासः इति एतानि दृश्यानि पुनः अत्र लिङ्गविषये कति लिङ्गानि भवन्ति पुनः अत्र संख्याविषये वर्णविषये बहवः पाठाः सन्ति बालानां कृते अत्र भाषावर्गः लेट् अस् कन्वर्स् इन् संस्कृतम् इति 18 दृश्यानि सन्ति लघुवाक्यानि सर्वत्र एतानि सर्वाणि भवद्भिः द्रष्टव्यानि श्रवणसंस्कारः अत्यावश्यकः पुनः पुनः श्रवणेन अस्माकं कथनं शुद्धं भवति यावत् कालं वयं सम्यक् न शृण्मः तावत् कालम् अस्माकं संभाषणे दोषाः आयान्ति आदौ श्रवणस्य संस्कारः साधनीयः तदर्थमेव अहम् एतानि दृश्यानि परिचाययामि भाषावर्गः पुनः अत्र शब्दानां विषये अत्र वर्ण उत्पत्ति विचारः भवन्तः जानन्ति ABCD Z पर्यन्तं तथैव संस्कृत वर्णमालायां स्वराः व्यञ्जनानि पुनः व्यञ्जनानि कवर्गः चवर्गः टवर्गः तवर्गः पवर्गः इति 5 वर्गाः सन्ति पुनः अवर्गीय व्यञ्जनानि सन्ति किन्तु एतानि अक्षराणि अस्माकं मुखात् कुतः कस्मात् स्थानात् उद्भवन्ति एतेषां वर्णानाम् उत्पत्तिस्थानं जन्मस्थानम् इदानीं भवन्तः एव वदन्तु क ख ग घ ज्ञ इति तदा ज्ञायते कवर्गस्य सर्वाणि अपि अक्षराणि कंठस्य मूलभागतः उत्पन्नानि भवन्ति किन्तु प फ ब भ म इति यदि वयं एतानि 5 अक्षराणि उच्चारयामः तदा अस्माकं ओष्ठयोः लिप्स् स्पर्शः भवति प फ ब भ म तदेव वर्ण उत्पत्ति विचारः इति उच्यते
तदनन्तरम् अत्र सन्धिविषये अपि दृश्यानि सन्ति। विसर्गसन्धि, स्वरसन्धि, व्यञ्जनसन्धि, पत्रलेखनं, समासस्य परिचयः, वाक्यप्रयोगः कर्तरि कर्मणि इति एतावन्ति बहूनि दृश्यानि सन्ति। एतानि सर्वाणि अपि अनेन आचार्येण नरसिंहय्य भट्ट, एषः अपि बेंगलूरु निवासी अस्ति, अनेन आचार्येण स्वयं निर्मितानि प्रकाशितानि। सः अन्यस्य कस्यचित् अपि साहाय्यम् अस्वीकृत्य स्वश्रमेण एतानि दृश्यानि निर्मितवान्। अस्तु, अतः यदा समयः भवति भवतां तदा अत्र आगत्य एतानि द्रष्टव्यानि। अग्रे गच्छामि। लिसन् टु संस्कृत क्लासेस् इति अहं किमपि लिखितवान्, अहमेव न स्मरामि। अस्तु, पश्यामि तावत् किम् अस्ति इति पश्यामः मिलित्वा। कथाश्रवणम्। अत्र कति कथाः सन्ति? अत्र तु 50 इति लिखितं, किन्तु अत्र तु 68 इति दृश्यते संख्या। तर्हि अत्र कति सन्ति इति अवलोकनीयम्। आदौ आत्मकथाः इति लिखितं 16 पर्यन्तं, तद् 16 भवति। तदनन्तरं शृणुकथाः इति लिखितम्। आत्मकथाः नाम याः कथाः आचार्येण एव रचिताः, तादृश्यः कथाः 16 सन्ति। पुनः अन्यत्र प्रकाशिताः कथाः एव अत्र श्राविताः, तादृश्यः कथाः 50 सन्ति। कथाश्रवणम् एतदर्थं कियन्तं कालम् आवश्यकं भवति इत्युक्ते 4 मिनिट्स्, 5 मिनिट्स्, 7 मिनिट्स्, 10 मिनिट्स् प्रतिदिनम् एकस्याः कथायाः श्रवणार्थम् अस्माकं क्लेशः न भवति। कथाश्रवणम् अत्यावश्यकम्। एकत्र श्रवणस्य संस्कारः, अपरत्र अस्माकं ज्ञानस्य वर्धनम्। यदा भवन्तः कथाः शृण्वन्ति, एकवारं, द्विवारं, त्रिवारं वा शृण्वन्तु, तामेव कथां पुनः पुनः शृण्वन्तु। तत्र वाक्यरचना कीदृशी अस्ति, तत्र क्रियापदं किम् अस्ति, तत्र प्रयोगः कीदृशः अस्ति, तत्र वक्ता किं वक्तुम् इच्छति, अत्र एतेषु सर्वेषु अंशेषु अस्माकम् अवधानं भवतु। कथाश्रवणम्। अस्तु, उत्तमं। लिसन् टु संस्कृत क्लासेस् इति लिखितवान्, अहम् अत्र स्टोरीस् इति परिवर्तयामि। अस्तु, अत्र पुनः भवन्तः जानीयुः, व्योमा संस्कृत फ्रॉम होम इत्यपि एका महती श्लाघनीया प्रशंसनीया संस्था बेंगलूरु नगरे एव स्थापिता अस्ति। ते अपि एतादृशानि बहुविधानि प्रकाशयन्ति। अत्र sanskritfromhome.org इति जालस्थानं दर्शयामि। अत्र किं लिखितं? कोर्स परिचय, preparatory course for level 2 of संस्कृत भारती एग्जाम्स। परिचयः, परीक्षा सज्जता वर्गः, पत्राचार संस्कृतस्य द्वितीयः स्तरः इत्युक्ते परिचयस्य पाठ्यक्रमः। यः पाठ्यक्रमः अस्माभिः सर्वैः अधुना अधीयानः अस्ति, सः एव पाठ्यक्रमः अत्र अपि उपलभ्यते। आचार्यायाः नाम अस्ति डॉक्टर महेश्वरी। अत्र निःशुल्कम्, अत्र शुल्कः नास्ति, नो फीस्, फ्री कोर्स। अत्र प्रविश्य भवन्तः एक्सेस् कोर्स इत्यत्र नुदित्वा भवन्तः अत्र सम्यक् पठितुम् अध्येतुम् अर्हन्ति। अत्रापि यदा यदा संशयाः भवन्ति, एकवारं दर्शयामि अत्र किं किम् अस्ति इति। पश्यन्तु, अत्र कंटेंट्स इत्यत्र अहं किञ्चित् जूम करोमि। पश्यन्तु, प्रीवियस क्वेश्चन पेपर्स, इंट्रोडक्शन, एग्जाम कॉर्नर, पुनश्च विशेष्य विशेषण भावः। अस्माकं परिचय ग्रन्थे प्रथमे एव पाठे अयं विषयः अस्ति, विशेष्य विशेषण भावः इति। प्रतिपाठं वीडियो भवति,
ऑडियो भवति, PDF स्लाइड्स् भवन्ति, पुनश्च अभ्यासार्थं प्रश्नाः, तेषां प्रश्नानाम् उत्तराणि अपि अत्र उपलभ्यन्ते. इंट्रोडक्शन स्वरसन्धि, स्वरसन्धि, पुनश्च कर्मणि प्रयोगः, लङ् लकारः, लकार प्रयोगः, मध्ये काचित् परीक्षा, पुनश्च अन्ये प्रत्ययाः, तव्यत् अन्यर् प्रत्ययाः, भावे प्रयोगः, अन्वयक्रमस्य अभ्यासः, किमपि वदन्ति वा नैव, क्रमस्य अभ्यासः, पुनश्च तत्र रिडल्स् चार्ट्, समस्या, सुभाषितानि, अनुवादपद्धतिः इति सर्वमपि पूर्वमेव रेकॉर्ड कृतं, मुद्रितम् अस्ति. अतः तस्मिन्नेव समये पाठः भवति, अहं तदा एव उपस्थित्य पाठनं कुर्याम् इति नियमः नास्ति. पूर्वमेव मुद्रितं, प्रकाशितं, प्रीवियस्लि रेकॉर्डेड एंड पब्लिश्ड. अतः यदा अवकाशः तदा अत्र प्रविश्य भवन्तः स्वाध्यायं, सेल्फ स्टडी, पुनरावर्तनं, रिविजन कर्तुम् अर्हन्ति. See, when I was studying this Pravesha Parichaya, these things were not there. Now so much of pre-recorded, beautiful, well-designed course material is there. So you should not depend only on me for the classes. In addition to that, the purpose for which I'm introducing these to you is that you get familiar and you make use of the best resources available on the internet, which are free. Some may be minimal charges and you can learn from them. Complete Parichaya course by Vyoma. Astu. Parichaya stare Swarasandhi Vishaye Adhikaha Pataha Santi. You get introduced to the concept of Sandhi in Parichaya. And in this level, we are focusing on Swarasandhi. In Shiksha Tritiya stare Tatra Vyanjana Sandhi, Visarga Sandhi. Two more types of Sandhis. So in case you want to learn just the Sandhi, there is a beautiful, but this is a paid product, very nominal, some 300 or 400 rupees only. But it is like a digital learning tool. Okay, it is not even 300, 297 rupees. It's a digital learning tool by which you can explore all the Sandhis. More than 400 people have used this particular and have given a rating of 4.8 and above. In this, you can see a lot of exercises, quizzes, games they have created for us to learn and understand Sandhi Prakaranam. In Parichaya, we have only Swarasandhi, but in this particular, for 297 rupees, you get Swarasandhi, Visarga Sandhi, and Vyanjana Sandhi. So it is useful for you till you complete your Kovida. Okay, that is a link that I've also shared here. The last and the most beautiful is digitalsanskrit.com. This also has been created by Vyoma. Why did Vyoma create this? They said all our time is going in Netflix and Jio Hotstar and Disney and Prime. So to give competition to them and to attract all of us towards Sanskritam, Vyoma, again, which is a based organization, has created this world's first e-learning in OTT format. You can find your various kinds of plans, all simple modules. See, you will have chanting related, language learning related, subhashitas, Vedanta, games and activities, bhakti, bhava samyutaha grantaha, vyakaranam, sahityam, dharmashastram, balanam krute, IKS nama Indian knowledge systems. Evameva atra shravyani audios santi, drishyani santi videos, kridatmakani santi, punascha adhyayanartam api kechana margaha santi. Then there are a lot of e-books also here, which once you register, you will be eligible to download and use them. So much is there, so much content. Now we are actually spoiled for choices. There is so much content available on the internet, which we cannot complain. I don't have help, I don't have material, I don't have time. While traveling, you can listen, see in your mobile. So much of that content is now on the internet, which you can make use. Astu. Maya
अत्र 13 सहायकानि मया दर्शितानि 13 सहायकानि उपकरणानि हेल्प रिसोर्सेस लर्निंग रिसोर्सेस मया दर्शितानि अस्तु भवद्भिः अवश्यमत्र आगत्य एतत् गूगल शीट भवतां सर्वेषां समीपम् अस्ति ईमेल पश्यन्तु तत्र प्रेषितम् अस्ति अवश्यमत्र आगत्य सम्यक् दृष्ट्वा एतेषां प्रयोगं कुर्वन्तु तदा अस्माकमेव महान् लाभः अस्तु इदानीं सुभाषितानां प्रवेशस्तरस्य सुभाषितानां प्रति गच्छामः अत्र क्रमशः पर्यायशः सर्वैः एतानि सुभाषितानि वक्तव्यानि एकैकः अपि जनः त्रीणि सुभाषितानि वदतु each of you please tell 3 subhashitams I will call out the names I will take a quick look at who is there in today's session Radhika Meghana Sharat Sai Prasad Satyaprema Aparna Seema okay good okay we will start with Sharat ji this is for me to understand how comfortable you are with pronunciation reading it will give me an idea also so please can you see do you want me to make it bigger okay so first 3 subhashitas please recite them Sharat ji सुभाषितानि प्रथम अयं निजः परो वेति गणना लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम् द्वितीय उद्यमेनैव सिद्धयन्ति कार्याणि न मनोरथैः न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः अत्र एकनिमिषम् एतत् सुभाषितम् इति अस्ति नपुंसकलिङ्गं पदं सुभाषितम् अतः प्रथमं द्वितीयम् इति वक्तव्यं प्रथमं सुभाषितं द्वितीयं सुभाषितं तृतीयं सुभाषितं यदि श्लोकः इति पदम् अस्ति चेत् श्लोकपदस्य किं लिङ्गं पुल्लिङ्गं तदा किं वक्तव्यं प्रथमः तदा प्रथमः श्लोकः द्वितीयः श्लोकः इति वक्तव्यम् अत्र सुभाषितम् इति अस्ति अतः प्रथमं सुभाषितम् इति वक्तव्यम् अस्तु पुनरेकवारं द्वितीयं वदतु शरत् महोदय द्वितीयं सुभाषितं उद्यमेनैव सिद्ध्यन्ति कार्याणि न मनोरथैः न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः साधु अग्रे तृतीयं सुभाषितं न कश्चिदपि जानाति किं कस्य श्वो भविष्यति अतः श्वः करणीयानि कुर्याद्दैव बुद्धिमान् अत्र किञ्चित् सहायं करोमि कुर्यात् प्लस् अद्य एव कुर्याद्यैव इति भवति अत्र पदत्रयम् अस्ति कुर्याद् अद्यैव अद्य कुर्यात् प्लस् अद्य प्लस् एव अतः कुर्याद् अद्यैव बुद्धिमान् साधु तर्हि अग्रे अपर्णा भगिनी 3 सुभाषितानि चत्वारि अत्र अहं वदामि प्रथमं तदनन्तरं द्वितीयं तदनन्तरं तृतीयं तदनन्तरं चतुर्थं सुभाषितं सदयं हृदयं यस्य भाषितं सत्यभूषितं कायः परहिते यस्य कलिस्तस्य करोति किम् पञ्चमं सुभाषितम् आचार्यात् पादमादत्ते पादं शिष्यः स्वमेध्या
पादं स्वमेधया स्वमेधया पादं सब्रह्मचारिभ्यः पादं कालक्रमेण च षष्ठम सुभाषितं छाया मन्यस्य कुर्वन्ति तिष्ठन्ति स्वयमातपे फलान्यापि परार्ताय वृक्षाः सत्पुरुषाः इव कश्चन दोष फलान्यपि इत्येव फलान्यपि परार्ताय वृक्षाः सत्पुरुषाः इव अत्र भगिनी एकवारं पुनः दर्शयामि छायाम् अन्यस्य इति पदविभजनं सो कथनसमये छायाम् अन्यस्य कुर्वन्ति वदतु भगिनी छायाम् अन्यस्य कुर्वन्ति तिष्ठन्ति स्वयमातपे स्वयम् अत्र किमस्ति स्वयम् आतपे फलान्यपि परार्ताय वृक्षाः सत्पुरुषाः इव पुरुषाः इव अस्तु अग्रे समाप्तं वा त्रीणि अपर्णा भगिनी अपि त्रीणि सुभाषितानि उक्तवती इदानीम् अग्रे सीमा भगिनी सप्तमं सुभाषितं जेदेकं सप्तमं सुभाषितानि त्यजेदेकं कुलस्यार्थो सप्तमं सुभाषितं त्यजेदेकं कुलस्यार्थे ग्रामस्यार्थे कुलं त्यजेत ग्रामं जनपदस्यार्थे आत्मार्थे पृथ्वीं त्यजेत अग्रे अष्टम सुभाषितम् उपकारेषु यः साधुः साधुत्वे तस्य को गुणः अपकारेषु यः साधुः स साधुरीति कीर्तितः नवमं सुभाषितं न किंचित साहस कार्यं कार्यविदा सहसा न किंचित सहसा कार्यं न किंचित सहसा कार्यं कार्यविदा किंचित क्रियते चेत् विविच्यैव तस्य श्रेयः परस्थितम् अत्र अन्तिमं पदम् अस्ति क्वचित् क्वचित् इति अस्ति अत्र पुनः तत् सुभाषितं वदतु भगिनी नवमं सुभाषितं न किंचित सहसा कार्यं कार्यविदा क्वचित् क्रियते चेत् विविचैव तस्य श्रेयः परस्थितम् अत्र किम् अस्ति विविच्य प्लस एव सो विविच्यैव विविच्यैव साधु अस्तु इदानीम् अग्रे सत्यप्रेमा भगिनी अस्ति वा इवागले बंतु महोदय इवाग तनक सिक्किल्ल चिंता नास्ति दशमं सुभाषितम् अत्र अस्ति तत् सुभाषितं पठतु भगिनी वयमिव परिदृष्टा वल्कलैस्त्वं तुकुलैः सम इव इह परिदोषो
निर्विषये निर्विषयो विषयः निर्विशेषो निर्विशेषो विषयः विशेषः विशेषः सा तु भवति दरिद्रो यस्य तृष्णा विशाला मनसि च परितुष्टे को को कोर्तवान् को दरिद्रः। साधु अत्र किञ्चित् स्पष्टीकरोमि अत्र कोर्थवान् इत्युक्ते तत्र कः प्लस् अर्थवान् सन्धिकार्यात् किं भवति कोर्थवान् कोर्थवान् अकारः न वक्तव्यः अकारः सैलेंट भवति दट् एस् सैन् यदस्ति तस्य नाम अस्ति अवग्रहः अवग्रहचिह्नं तत्तु केवलं तत्र अकारः आसीत् इति सूचनार्थं किन्तु उच्चारणं न कर्तव्यम् अतः कोर्थवान् को दरिद्रः कोर्थवान् को दरिद्रः उत्तमम् इदानीं भवति एव प्रथमं द्वितीयं सुभाषितम् अयं निजं परो वेति गुणाना लघुचेतसाम् उदार वरितानां तु वसुदैव कुटुम्बकम्। अयं निजः परो वेति गणना लघुचेतसाम् पुनरेकवारं भगिनी अयं निजः परो वेति गुणाना गणना लघुचेतसाम् उदार चरितानां तु वसुदैव कुटुम्बकम्। द्वितीयम् न श्रूयते भगिनी सिंहस्य श्रोतुं शक्नुवन्ति वा भगिन्याः ध्वनिं वॉइस ब्रेकेज भगिन्याः वा ममापि वा भगिन्याः अस्तु अस्तु प्रायः तत्र कनेक्शन सम्यक् नास्ति चिन्ता कनेक्शन अग्रे गच्छामः अपर्णा भगिनी उक्तवती राधिका भगिनी पुत्तूर्तः तृतीयं चतुर्थं पंचमं तृतीयं सुभाषितं न कश्चिदपि जानाति किं कस्य श्वो भविष्यति अतः श्वः करणीयानि कुर्याददैव बुद्धिमान् कुर्याद् अद्यैव बुद्धिमान् पुनः तत्र श्वः इति न श्वः न कश्चिदपि जानाति किं कस्य श्वो भविष्यति अतः श्वः करणीयानि कुर्याद् अदैव बुद्धिमान्। एवं भवतु उच्चारणम् अत्र अहं लिखामि एवं भवतु श्वः नाम एवम् उच्चारणम् एवम् अस्ति श्वः इति हकारद्वयं नास्ति श्वः अस्तु चतुर्थं सुभाषितं सदयं हृदयं यस्य भाषितं सत्यभूषितं कायः परहिते यस्य कलितस्य करोति किम्। साधु उत्तमं पंचमं
पञ्चमं सुभाषितम् आचार्यात् पादमादत्ते पादं शिष्यः स्वमेधया पादं सब्रह्मचारिभ्यः पादं कालक्रमेण च। साधु भगिनी, धन्यवादाः। तर्हि धन्यवादः। अग्रे मेघना भगिनी। षष्ठं सुभाषितम् छायामन्यस्य कुर्वन्ति तिष्ठन्ति स्वयम् आपते फल अन्यपि परार्थाय वृक्षाः सत्पुरुषाः इव। अत्र स्वयं आतपे, आतपः नाम तापः, हीट्, स्वयं आतपे। पुनः अत्र द्वितीय पंक्तौ फलानि अपि, फलान्यपि। पुनरेकवारं सम्पूर्णं सुभाषितम्। छायामन्यस्य कुर्वन्ति तिष्ठन्ति स्वयं मातपे फलन्यपि परार्थाय वृक्षाः सत्पुरुषाः इव। फलान्यपि, फलान्यपि। अस्तु, अग्रे। सप्तमं सुभाषितं त्यजेदेकं कुलस्यार्थे ग्रामस्यार्थे कुलं त्यजेत् ग्रामं जनपदस्यार्थे आत्मार्थे पृथ्वीं त्यजेत्। तत् अन्तिमं पदद्वयं पुनः वदतु। आत्मार्थे पृथ्वीं त्यजेत्। तत्र पदद्वयम् अस्ति अस्माकं वाङ्मये। एकम् अस्ति, लिखामि अत्र, पृथ्वी इति एकं पदम् अस्ति, अपरं पदम् अस्ति पृथिवी इति। सर्वे सम्यक् पश्यन्तु, पृथ्वी अपि साधुपदं, पृथिवी अपि साधुपदम्। अत्र सुभाषिते किम् अस्ति? पृथिवी, इकारः श्रावणीयः। पुनः तदेव वदामि। किं तत् अन्तिमपदत्रयम्? आत्मार्थे पृथिवीं त्यजेत्। अस्तु, तर्हि त्रीणि वाचितानि वा? नैव, इतोपि अष्टमं सुभाषितम् उपकारिषु यः साधुः साधुत्वे तस्य को गुणः अपकारिषु यः साधुः स साधुरिति कीर्तितः। अत्र उपकारिषु अपकारिषु ह्रस्व इकारः, उपकारिषु अपकारिषु, न तु उपकारीषु, उपकारिषु अपकारिषु। पुनरेकवारम् अन्तिमं पदमस्ति कीर्तितः। उपकारिषु यः साधुः साधुत्वे तस्य को गुणः अपकारिषु यः साधुः स साधुरिति कीर्तितः। अस्माकं गणे अन्ये के सन्ति? किम् अहं सर्वेषाम् अंकित आगतवान् वा? अंकित अस्ति वा अद्य? साई प्रसादः अस्ति वा पुट्टपर्तितः? अस्ति। अस्तु, तर्हि नवमं दशमं च। नवमं सुभाषितं न किञ्चित् सहसा कार्यविदा क्वचित् क्रियते चेत् विविच्यैव तस्य श्रेयः करस्थितम्। साधु। अग्रे। दशमं सुभाषितं वयमिह परितुष्टा वल्कलैस्त्वं दुकूलैः सम इह परितोषो निर्विशेषो विशेषः स तु भवति दरिद्रो यस्य तृष्णा विशाला।
कृष्ण तत्र ऋकारः अस्ति तृष्णा यस्य तृष्णा विशाला मनसि च परितुष्टे कोऽर्थवान् को दरिद्रः। इदानीं कृष्णः अस्ति वा पुट्टपर्तितः साई कृष्णः नास्ति। प्रतिभा भगिनी अस्ति वा कनकपुरतः तर्हि सर्वेषाम् अवकाशः अभवत् इति अहं चिन्तयामि। अंकित अस्ति सर। अंकित भवान् अस्ति वा? अंकित you are there? Can you hear me? Would you like to try to read or after few days? After few days. Okay, no problem. You keep listening when others are trying to, so that you get used to it. Because the subtle difference between Hindi and Sanskritasya ucharanam, that let your ears get used to it. Okay, sadhu. Idanim shabdanam prati gacchamaha. So let me first show you what are the different shabdas that all of you have learnt in Pravesha. The shabdas that all of you have already learnt in Pravesha. I want to show you this table so that you know so much you all have learnt. Bahavaha shabdaha bhavadbihi adhitaha. Atra drishyate iti aham manye. Antimaha varnaha iti pratama stambhe. Lingam trishu stambeshu. Pullingam, strilingam, napumsakalingam. Akaranta pullingam Rama shabdaha. Ikaranta pullingam Hari shabdaha. Ukaranta pullingam Guru shabdaha. Rikaranta pullingam Kartru shabdaha Pitru shabdaha. Okaranta pullingam Go shabdaha. Etavat paryantam antimaha varnaha. Shabdasya antimaha varnaha swaraha asti. Akara, ikara, ukara, rukara, ekara, okara. Evam. अत अत्र आरभ्य इतः आरभ्य शब्दस्य अन्तिमः वर्णः अस्ति व्यञ्जनं जकारान्तः अथवा ककारान्तः वणिक् अथवा अत्र वणिज् इत्यपि उच्यते वणिज् वणिज् नाम ट्रेड्समैन बिजनेसमैन इति अर्थः तकारान्तः मरुत् पचत् धीमत् महत् नकारान्तः आत्मन् राजन् गुणिन् शकारान्तः तादृश सकारान्तः वेधस् विद्वस्. So you have learned quite a few shabdas in just pullinga. Then in strilinga, which you have already learnt, is akaranta strilingam Rama, rasva ikarantah Mati, dheerga ikarantah Gauri, Stri, Shri, Lakshmi, ukarantah Dhenuhu, ukarantah Vadhuhu, Rikarantah Matru, Swasra, then Takarantah Sarit, Dhakarantah Kshud. Kshud means Bubuksha, hunger. Then Shakarantah, so here I'll also write it as Dish. Dik or Dish means direction. Yeah, so these are the Strilinga Padani. Then you have learned Napumsakalinga Padani. Jnana, Ikarantaha Vari. Vari nama Jalam. Ukarantaha Madhu. Madhu is honey. H-O-N-E-Y. Honey. Ukar. Atra doshaha kritaha. This is Kartru. Should be down. Kartru. Kartru. Rikarantaha. Then Takarantaha Jagat Dadhat. Then Nakarantaha Karman Shabda. Naman Shabda. Sakarantaha Vachas. So the different combinations which you have learnt across Pullingam, Strilingam, Napumsakalingam, Swaraha, Swarantaha and Vyanjanantaha is 26 different type of Shabdas you are familiarized in Pravesha. Apart from that, you have also got some familiarity in Sarvanama Shabdaha, which we will see in our subsequent class. For now, I want to spend some time making you repeat those Shabdas and asking you to frame simple sentences. Okay, now the exercise will be reciting these Shabdas and also asking you to frame some
simple sentences. So for the very first Shabda, Rama Shabda, instead of seeing Rama Shabda, I will take a slightly different word. I will take Vriksha. Let me take Vriksha. I will share screen so that you can see and then you can tell. Again, I'm going to ask first Sharat. So when you say, you have to tell in this order. Vriksha, Akarantaha, Pullingaha. Then you tell all the forms. Vrikshaha, Vrikshau, Vrikshaha. Until He Vriksha, He Vrikshau, He Vrikshaha. After doing that, I want you to form at least 3 sentences using any one word in Ekavachanam. Then sentence number 2, Dvivachana Rupam Upayujya. Sentence number 3, Bahuvachanam Rupam Upayujya Laghu Vakyam. Astu, Sharat Mahodaya. Akaranta Pullingah Vriksha Shabdah. Ekavachanam Vrikshaha. Dvivachanam Vriksho. Bahuvachanam Vrikshaha. Vriksho. Vrikshan. Vrikshena. Vrikshabhyam. Vrikshai. Vrikshaihi. Vrikshaihi. Vrikshaya. Vrikshabhyam. Vrikshebhyah. Vrikshad. Vrikshat. Vrikshabhyam. Vrikshebhyah. Vrikshasya. Vrikshayoho. Vrikshayam. Vrikshanam. Atra. Vrikshanam. Vrikshanam. Vrikshasya. Vrikshayoho. Vrikshanam. Vrikshe. Vrikshayoho. Vriksheshu. He Vriksha. He Vrikshau. He Vrikshaha. एकनिमिषम् अहं व्हाइट बोर्ड एक्टिवेट करोमि तदा अहं स्क्रीन मध्ये लेखितुं शक्नोमि एकनिमिषम् then I can write in case any mistake is there. Good. Yeah. Now Sharat Mahodaya kimapi atra ekam padam atra kimapi ekam padam svikritya ekam laghu vakyam. Vriksham द्वितीय विभक्ति वृक्षम वृक्षम फलम ददाति वृक्षम फलम ददाति इति वाक्यम् अधुना अत्र कश्चन परिष्कारः कर्तव्यः ओके so the correct will be instead of vriksham here we have to say anybody can tell me what is the right word to use here वृक्षात् फलं ददाति पुनरेकवारं भगिनी अपर्णा भगिनी वा सत्यप्रेम किं पदं प्रथमं पदं वृक्षात् प्रथमं पदम् अत्र वृक्षः फलं ददाति इति भवतु वृक्षः कः फलं ददाति कः फलं ददाति वृक्षः फलं ददाति प्रथमा विभक्ति always indicates कर्ता the doer of the action ददाति gives कः ददाति वृक्षः ददाति वृक्षः फलं ददाति अहम् एकं प्रश्नं पृच्छामि शरत् महोदय वृक्षः किं फलं ददाति वृक्षः आम्रफलं ददाति उत्तमं वृक्षः आम्रफलं ददाति इदानीं अपर्णा वृक्षे फलम् अस्ति एकनिमिषं तर्हि किं वाक्यम् उक्तं वृक्षे किम् उक्तं वृक्षे फलम् अस्ति एतदपि साधुवाक्यं वृक्षे फलम् अस्ति ओके वृक्षे फलम् अस्ति यथा प्रथमा विभक्त्याः अर्थः कर्ता अस्ति तथैव सप्तमी विभक्तेः कः अर्थः इत्युक्ते वृक्षे फलं सन्ति एकनिमिषम् आगच्छामि सत्यप्रेमा भगिनी अधिकरणं सप्तमी विभक्त्याः अर्थः अस्ति अधिकरणम् अधिकरणं नाम आधारः
बेस् तर्हि फलं कुत्र अस्ति वृक्षे फलम् अस्ति इदानीं सत्यप्रेम भगिनी अन्यदेकं वाक्यम् उक्तवती वृक्षे डैश सन्ति वृक्षे डैश फलानि सन्ति वृक्षे फलानि सन्ति अत्र बहुवचनं भवतु वृक्षे फलानि सन्ति फलानि सन्ति इदानीं शरत् महोदय द्वितीयं वाक्यं वदतु द्विवचनं रूपं यत्किमपि द्विवचनं रूपं स्वीकृत्य सप्तसु अपि विभक्तिषु यत्किमपि द्विवचनं रूपं स्वीकृत्य एकं वाक्यं वृक्षयो फलानि भवति पुनरेकवारं वृक्षयो वृक्षयोः दाडिफलं सन्ति दाडिमफलं सन्ति अस्ति वाक्यं वृक्षयोः दाडिमफलम् अस्ति अत्र सप्तमी विभक्तिः षष्ठी विभक्तिः सप्तमी विभक्तिः समानं रूपं किन्तु अत्र सप्तमी विभक्तिः वृक्षयोः दाडिमफलम् अस्ति अस्तु इदानीम् अपरं वाक्यं बहुवचनतः अस्ति या सन्ति एकमेव फलं किल अत्र क्षम्यताम् अहम् इरेस् कृतवान् फलम् अस्ति फलानि सन्ति दाडिमफलम् अस्ति दाडिमफलानि सन्ति साधु इतोपि एकं वाक्यं बहुवचनरूपं स्वीकरोतु कुत्र विभक्ति बहुवचनं विभक्तिः भवतः इष्टा विभक्तिः विच एवर विभक्ति यू वांट भवतः इष्टा विभक्तिः योर फेवरेट विभक्ति वृक्षाः अरण्ये सन्ति उत्तमं वाक्यं वृक्षाः अरण्ये सन्ति वेरी गुड वृक्षाः अरण्ये सन्ति उत्तमं साधु प्रयोगः अधुना अपर्णा भगिनी अग्रिमं शब्दं पश्यामः इकारान्तः पुल्लिङ्गशब्दः इकारान्तः पुल्लिङ्गशब्दः अहम् अत्र कवि शब्दं पश्यामः भगिनी उच्चैः वदतु इकारान्तः पुल्लिङ्गः कवि शब्दः कविः कवि कवयः कवीन् कवि कवीन् कविना कविभ्यां कविभिः कवये कविभ्यां कविभ्यः कवे कविभ्यां कविभ्यः कवे कवयोः कवीनां महोदय कवौ अत्र कवौ कव्योः कविषु हे कवे हे कवि हे कवयः अत्र कवीषु न कविषु पुनः अत्र कवेः कवेः न तत्र विसर्गः अस्ति कवेः पुनरेकवारं भगिनि फ्रॉम स्टार्टिंग आम् आदितः कवि इकारान्तः पुल्लिङ्गः कवि शब्दः कविः कवि कवयः कविं कवि कवीन् कविना कविभ्यां कविभिः कवये कविभ्यां कविभ्यः कवेः कविभ्यां कविभिः कविभ्यः कवेः कवयोः कवीनां कवौ कव्योः कवीनां कवौ कव्योः कविषु हे कवे हे कवि हे कवयः साधु इदानीं वाक्यत्रयम् एकवचनतः एकं पदं तथैव यथा शरत् महोदयः रचितवान् तथैव कविः गृह कविः काव्यं रचितवान् नैव नैव अपर्णा भगिनी एव वदेत् अन्ये साहाय्यं मा कुर्वन्तु चतुर्थी अपर्णा भगिनी एव कवेः बहिः
जनाः सन्ति ओ कवेः बहिः जनाः सन्ति okay, let me write first and then I will suggest the correction कवेः बहिः जनाः सन्ति. Okay, so here I will make a small correction. Instead of bahih is outside, so instead of bahih we can say puratah, कवेः पुरतः, in front, or we can say prushtatah, which means behind. इदानीं मम प्रश्नः, कवेः इति द्विवारम् आगच्छति, अत्र पंचमी विभक्तिः वा षष्ठी विभक्तिः वा? षष्ठी. साधु, अत्र षष्ठी विभक्तिः. कवेः पुरतः जनाः सन्ति अथवा कवेः पृष्ठतः जनाः सन्ति. If the people are on to the right side of the poet, then what will you tell? वामतः. Vamatah, that is left side. If they are on to the right side, दक्षिणतः. right side dakshinatah. right side dakshinatah, left side vamatah, front puratah, back side prushtatah. Very good. भगिनी द्वितीयं वाक्यं वदतु. द्विवचनं रूपं स्वीकरोतु. इदानीं षष्ठी विभक्तिः ओवर्, यू कांट यूज षष्ठी विभक्ति नौ, यू ऑलरेडी यूज्ड. नूतनः नियमः, वन्स यूज्ड कांट यूज अगेन. पठति पठतः, कवि पठतः. अपर्णा भगिनी चतुरा अस्ति. कवि पठतः. अस्तु, कवि किं पठतः? इतोपि एकं पदं योजय. कवि पुस्तकं पद्यं महाभारत, कवि महाभारत पुस्तकं पठतः. कवि महाभारत पुस्तकं पठतः. साधुवाक्यं. तर्हि अत्र द्वितीया विभक्तिः वा प्रथमा विभक्तिः वा? प्रथमा. सो प्रथमा अपि समाप्ता. इदानीं बहुवचन रूपं स्वीकृत्य एकं वाक्यं. कविषु न शक्यते, भवती पास कर्तुं शक्नोति, तदा एव अन्यः वदेत्. पास, अहं पास करोमि. पास करोतु, अहं -1 स्कोर लिखामि. ओके, पास करो. कः वदेत्? यू आर पासिंग टू हूम? राधा भगिनी. राधिका भगिनी. पास क्वेश्चन. बहुवचनं रूपम् उपयुज्य एकं वाक्यं. कवयः पद्यानि लिखन्ति. अतीव सरलम्, उत्तमं. कवयः पद्यानि लिखन्ति. साधु, कवयः पद्यानि लिखन्ति. अस्तु, इदानीं राधिका भगिन्याः एव अवकाशः भवतु. अग्रे नूतनं शब्दं पठामः. तत्र ह्रस्व इकारान्तः अभवत्. इदानीम् उकारान्तं पदं पश्यामः. उकारान्तं किं पदं वक्तुम् इच्छति भगिनी? उकारान्तस्य राधिका भगिनी. गुरु एव वा? अस्तु, तदेव स्वीकुर्मः. उच्यतां भगिनी. उकारान्त पुल्लिङ्गः गुरु शब्दः. गुरुः गुरु गुरवः. गुरुं गुरु गुरून्. गुरुणा गुरुभ्यां गुरुभिः. गुरवे गुरुभ्यां गुरुभ्यः. गुरोः गुरुभ्यां गुरुभ्यः. गुरोः गुरुवोः गुरूणां. गुरौ गुरुवोः गुरुषु. हे गुरो हे गुरु हे गुरवः. वाक्यत्रयम्. गुरुः पाठं वदति. गुरुः पाठं वदति. अत्र गुरुः इति प्रथमा विभक्तिः. द्वितीयं वाक्यं. गुरवे नमः. उत्तमं. गुरवे नमः. अस्माकं मन्त्रेषु आदौ एव आगच्छति. गुरवे नमः. अत्र किमर्थं भगिनी चतुर्थी विभक्ति रूपं प्रयुक्तम्?
चतुर्थी विभक्ति किमर्थं चतुर्थी? स्वस्ति नमः हा ಬಂದಾಗ ಚತುರ್ಥಿ ವಿಭಕ್ತಿ. साधु स्वस्ति स्वधा स्वाहा सर्वे शृण्वन्तु स्वधा स्वाहा नमः वषट् यदा एतानि उपपदानि उपपदं नाम समीपे विद्यमानं पदम् उपपदं यदि नमः अपि यदा एतानि पदानि प्रयुज्यन्ते तदा चतुर्थी विभक्तिः प्रयोक्तव्यः. चतुर्थी विभक्ति अत्र नमः इति अस्ति अतः गुरवे नमः गुरुं नमः गुरुणा नमः इति प्रयोगाः अशुद्धाः. गुरवे नमः एव साधुप्रयोगः. अस्तु सम्यक्. एतानि स्वस्ति स्वधा स्वाहा नमः वषट् मन्त्रेषु एतानि पदानि श्रूयन्ते. उत्तमम्. तृतीयं वाक्यं भगिनी द्विवचनं बहुवचनं भवतु. गुरवः शालां गच्छन्ति. गुरवः शालां गच्छन्ति. साधु. गुरवः शालां गच्छन्ति. राधिका भगिनी अग्रे कस्य अवकाशः भवतु? अग्रे कः वदेत्? भवती एव सूचयतु. कस्य अवकाशः भवतु अधुना? ಯಾರಿಗೂ ಆದಿತ್ತು ಸರ್. अस्तु मेघना भगिनी. ऋकारान्तशब्दः पितृशब्दः. ऋकारान्तशब्दः पितृशब्दः. अस्तु पितृ ऋकारान्तः पुल्लिङ्गः. प्रथमः पिता पितरौ पितरः. द्वितीया पितरं पितरौ पितृन्. तृतीया पित्रा पितृभ्यां पितृभिः. चतुर्थी पित्रे पितृभ्यां पितृभ्यः. पंचमी पितुः पितृभ्यां पितृभ्यः. षष्ठी पितुः पितरौ पितॄणाम्. एतद् रूपं किम् अस्ति भगिनि? पित्रोः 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 पितॄणां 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 पितॄणां. सप्तमी पितरि पित्रोः पितृषु. संबोधनं हे पितः हे पितरौ हे पितरः. साधु. यदा मेघना भगिनी शब्दं वाचयति तदा अन्ये अपि अभ्यासं कुर्वन्तु मनसि. किमर्थम् एवं शब्दाभ्यासः क्रियते इत्युक्ते पुनस्मारणार्थम्. अस्तु मेघना भगिनी वदति अहं किञ्चित् कालं निद्रां करोमि इति मास्तु. भवन्तः अपि मनसि अभ्यासं कुर्वन्तु. मेघना भगिनी. विभक्ति महोदय. किं शरत् महोदय? षष्ठी विभक्ति बहुवचनं पितॄणां पितॄन् पितॄणाम् इति. पितृ एतत् अस्ति एतत् अस्ति. पितॄणां पितृ गुरु उच्चारणम्. अत्र गुरु इति न दीर्घस्वरः ऋ अत्र दीर्घस्वरः पितॄणाम् इति. इदानीं जानाति महोदय. अत्रापि पितॄन् ऋ इति पितॄन्. अत्रापि दीर्घ ऋकारः अत्रापि दीर्घ ऋकारः. स्थलद्वये दीर्घ ऋकारः. ह्रस्वः दीर्घः. मेघना भगिनी वाक्यरचना. पितरौ बालकं पितरौ पुत्रं द्विचक्रिका ददतः. द्विचक्रिका दत्तः. दत्तः.
साधु दत्तः अत्र पितरौ अत्र दोषः अस्ति प्रयत्नं करोति वा शुद्धीकर्तुं पुत्रः नो मेघना भगिनी पितरौ अत्र किं भवतु चतुर्थी विभक्ति भवतु पुत्रय पुत्राय पुत्राय अत्र किं भवति द्विचक्री द्विचक्रिकां द्विचक्रिकां दत्तः ददाति दत्तः ददति इति रूपाणि तदपि यदा वयं क्रियापदस्य अभ्यासं कुर्मः तदपि पश्यामः ददाति ददाति द्विवचने दत्तः ददति किञ्चित् विशिष्टं धातुपदमस्ति अतः पठति पठतः पठन्ति इतिवत् न श्रूयते कश्चन विशेषः अस्ति उत्तमं वाक्यं पितरौ पुत्राय द्विचक्रिकां दत्तः इदानीम् अहं प्रश्नं करोमि मेघना भगिनी पितरौ इत्यस्य कः अर्थः माता पिता वेरी गुड संस्कृतवाङ्मये संस्कृतभाषायां पितरौ इत्यस्य अर्थः अस्ति माता च पिता च अत्र एकशेषसमासः इति एकः समासः अस्ति we indicate by telling pitarau we are actually referring not to two fathers but to parents that refers to mata cha pitarau but pitarau can also mean pita cha also pita cha also maybe one is a father because he has given birth other can be because he has brought him up with lot of love and affection but not his direct father but he has played the role of a father so that also can be taken as pita cha pitarau उत्तमम् अपरं वाक्यं भगिनी देवः पितॄणां पिता अस्ति उत्तमं देवः पितॄणां पिता अस्ति तदेव भगवद्गीतायाम् अपि भगवान् श्रीकृष्णः वदति अहं पितॄणां पिता अहं पितामहः अस्मि इति भगवान् श्रीकृष्णः वदति अहं पितामहः अस्मि इति साधु द्वितीयं वाक्यमपि साधु if anybody has doubt in the sentence told by the other person in the class you can quickly interrupt and say can you explain the meaning or is it correct or it should be like this you can tell good तृतीयं वाक्यं भगिनी षष्ठी विभक्तिः अपि प्रयुक्ता पुत्री पितरौ पुत्री पित्रोः कृते कारयानं क्रीणाति अस्तु अस्तु कार्यानं वा अस्तु कार् इत्येव लिखामि कार्यानं किं क्रियापदं क्रीणाति साधु क्रीणाति कः अर्थः बै बॉट परचेस टू बाय परचेस बाय क्रीणाति पुत्री पित्रोः कृते okay this shashti vibhakti is a substitute this kind of krute usage is a substitute for which vibhakti it's a substitute for chaturthi instead of telling pitrubhyam you can use shashti and add the word krute shashti and adding the word krute is equal to chaturthi sorry something else got opened is equal to chaturthi एक संशयः अस्ति पृच्छतु भगिनी अत्र यदि वयं पितृभ्यां पित्रोः पितरौ इति वयं we use it every time in द्विवचनम is it माता पिता च
अथवा एवं पिता तथा नास्ति, तदेव द्विवचनस्य अत्र माता च पिता च इति एकः अर्थः, अपरः अर्थः अस्ति पिता च इत्येव। अस्तु अस्तु। किन्तु अत्र प्रथमः पिता अस्ति जनकः, यः पुत्रीं वा पुत्रं वा जनयति। अत्र द्वितीयः पिता कः इत्युक्ते गुरुः वा भवेत्, कश्चन अन्यः बन्धुजनः ज्येष्ठः यः पुत्रं वा पुत्रीं पालयति पोषयति तादृशः महाजनः अपि पितृवत् भवति। अतः पितरौ नाम एषः अर्थः अपि स्वीकर्तुं शक्यते। अस्तु, उत्तमः प्रयासः, उत्तमानि वाक्यानि, अभिनन्दनानि। अग्रे कः वदेत् मेघना भगिनी? एक नाम वदतु यस्य अवकाशः न आगता। साई प्रसाद महोदय। साई प्रसाद महोदयः पुट्टपर्ति क्षेत्रतः। अस्तु, तस्य कृते अपि ऋकारान्त शब्दमेव स्वीकुर्मः, किन्तु तत्र सूक्ष्म भेदः अस्ति। कर्तृशब्दं स्वीकुर्मः। साई प्रसाद महोदय। I forgot the meaning of the word itself. कर्तृ, अत्र कर्तृ नाम डुअर, कर्ता, प्रथमा विभक्ति एकवचनं कर्ता, डुअर। ऋकारान्तः पुंलिङ्गः कर्तृशब्दः। कर्ता कर्तारौ कर्तारः, कर्तारं कर्तारौ कर्तॄन्, कर्त्रा कर्तृभ्यां कर्तृभिः, कर्त्रे कर्तृभ्यां कर्तृभ्यः, कर्तुः कर्तृभ्यां कर्तृभ्यः, कर्तृः कर्तृः कर्त्रो ऋकारान् कर्तुः ओके, कर्त्रोः कर्तॄणाम्। अग्रे कर्तरि कर्तरो कर्त्रो कर्तृषु। हे कर्तः हे कर्तारौ हे कर्तारः। सर्वत्र यत्र विसर्गः अस्ति कदाचित् कर्त्रोः कर्त्रोः कर्तारः इति तत्र स्पष्टम् उच्चारणं भवतु। अस्तु, सम्यक्। इदानीं वाक्यं सरलं वाक्यं, यत्र पदद्वयम् अस्ति चेदपि चिन्ता नास्ति। सरलं वाक्यमपि साधुवाक्यं भवतु, तदेव चिन्ता नास्ति। भगवानेव सर्वकर्ता। उत्तमं। भगवान् एव सर्वकर्ता अस्ति इति किमपि क्रियापदम्। भगवान् एव सर्वकर्ता अस्ति। उत्तमं। द्वितीयं वाक्यम्, अत्र प्रथमा विभक्ति समाप्ता। पास् अपि अवकाशः अस्ति। पास् कस्य कृते? यस्य अवकाशः न प्राप्तः, whoever has not got chance, you can pass only to them. Okay, who didn't get? अंकित महोदयः। अंकित महोदय अधुना न वदति, अनन्तरं वदति। I think only सीमा भगिनी अस्ति वा?
सीमा भगिनी नास्ति वा पाठे? सीमा भगिनी is not there. Who are there participants? How do I see participants? Radhika. Astu. Radhika Bhagini. You can pass to Radhika Bhagini. Yes. Radhika Bhagini. Vakyadvayam. कर्तृ मीनिंग महोदय? कर्ता. कर्ता. यः कार्यं करोति सः कर्ता. कर्तृ इति मूलरूपम् अस्ति. तस्य प्रथमा विभक्ति एकवचनं रूपं कर्ता. यथा कन्नड भाषायां कर्ता नाम यः कार्यं करोति सः कर्ता. कर्ता क्षीरं पिबति करेक्ट वा महोदय? कर्ता क्षीरं पिबति नाम कः कर्ता? इदानीम् एकं पदम् अस्ति कार्यकर्ता. कार्यकर्ता नाम वालंटियर इति. लोके अस्य पदस्य अर्थः अस्ति वालंटियर इति. कार्यकर्ता इति. कर्मकर्ता इत्यपि पदम् अस्ति. कर्मकर्ता इत्युक्ते यः कार्यं करोति वेतनं प्राप्नोति, धनं प्राप्नोति, वेजस् स्यालरी तगोಳ್ತಾರೆ ಕೆಲಸ ಮಾಡಿ. कर्मकर्ता इति. अत्र वाक्यं शुद्धमेव अस्ति. कर्ता क्षीरं पिबति साधु. इतोपि एकं बहुवचनम् उपयुज्य जानामि. पास् करोतु. अहं न पाठयिष्यामि. किं सत्यप्रेमा भगिनी? ಈ ಕರ್ತೃ ಪದ ನಾವು ಪಾಠದಲ್ಲಿ ಬಂದಿಲ್ಲ ನಮ್ಗೆ. ಪರವಾಗಿಲ್ಲ, ಈಗ ಅಭ್ಯಾಸ ಮಾಡ್ಕೊಳ್ಳೋಣ. ಅದಕ್ಕೆ ಅರ್ಥ ಆಗ್ತಾ ಇಲ್ಲ, ಹೇಳಕ್ ಬರ್ತಾ ಇಲ್ಲ. ಟ್ರೈ ಮಾಡಿ. Anybody else? Open to anybody. 1 or 2 sentences so that we get understanding of this padam, how to use. Is this correct? Kartarah bahumanam alabhat. Kartarah bahumanam alabha. What is the last letter? Alabhat. No, atra bahuvachanam. So we'll write alabhan. But labh is labhate is napums atmanepadi dhatuh. So alabhanta we should write. Alabhanta. Alabhata, alabhetam, alabhanta. Alabhanta. Can I try? So this sentence, avashyam. So kartarah bahumanam. Bahumanam means what in your mind, Sai Prasad? Reward. अत्र संस्कृते बहुमानं नाम रेस्पेक्ट. मानं रेस्पेक्ट. अत्र रिवार्ड इति अर्थः नास्ति. पदं साधु पदं, किन्तु अर्थः भिन्नः. बहुमानं अलभन्त इति अर्थः संस्कृते. What word is correct word for रिवार्ड? पारितोषिकम् इति एकं पदम् अस्ति. पारितोषिकं. पुनश्च उपायनम् इति अपरं पदम् अस्ति. उपायनम्. गिफ्ट, रिवार्ड, अवार्ड एतेषु अर्थेषु एतानि पदानि सन्ति. बहुमानम् अपि उत्तमं पदं, किन्तु अत्र अर्थः आदरः. आदरः, रेस्पेक्ट. सम्मानः, सम्मानः, बहुमानः इति अत्र अर्थः अस्ति. Mahodaya, somebody wanted to try? Yes. कर्तुः अपर्णा भगिनी वा? वदतु भगिनी. कर्तुः मधुरै-नगर बहिः कार्यं कर्तुं गमिष्यति. एकवारं. कर्तुः मधुरै-नगरं बहिः कार्यं कर्तुं गमिष्यति. किञ्चित् परिवर्तनं करोमि. कर्ता मधुरै-नगरात् बहिः
कार्यं कर्तुं गमिष्यति कार्यं कर्तुं कार्यं कर्तुं गमिष्यति अत्र यदा बहिः इति उपपदम् आगच्छति तदा अवश्यं सप्तमी विभक्तिः एव प्रयोक्तव्या अतः नगरात् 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 बहिः कार्यं कर्तुं गमिष्यति कः गमिष्यति कर्ता गमिष्यति कर्ता गमिष्यति कुत्र गमिष्यति मदुरै नगरात् बहिः किमर्थं गमिष्यति कार्यं कर्तुं गमिष्यति अस्तु कोऽपि एकं वाक्यं तदनन्तरं पाठं समापयामः एकं वाक्यं वक्तुं शरत् महोदय अहं प्रयत्नं करोमि अवश्यं महोदय अहं न पठामि कः सत्या भगिनी सत्या भगिनी अधुना अद्य समयः समाप्तः अग्रिमपाठे भवत्याः प्रथमः अवसरः स्टार्ट् वित् यू इन् द नेक्स्ट् सेशन् एकं वाक्यं शरत् महोदय एकं वाक्यं कर्ताः कार्यम् अकरोत् पुनः किं प्रथमं पदं किं कर्ता कार्यम् अकरोत् साधु क्षम्यतां कर्ता कार्यम् अकरोत् अत्र कः लकारः अकरोत् अत्र कः लकारः लङ् लकारः अस्य लकारस्य कः अर्थः भूतकालः भूतकालः लङ् लकारः भूतकालः लङ् लकारः लङ् लकारः एकवचनं प्रथमपुरुष एकवचनं कर्ता कार्यम् अकरोत् अस्तु इदानीम् अहं स्क्रीन् शेर् स्थगयामि एकनिमिषं तद् रेकार्डिङ्ग् अपि मङ्गलम् उक्त्वा रेकार्डिङ्ग् स्थगयामि तदनन्तरं चर्चा कर्तव्या चेत् करिष्यामः आदौ मङ्गलं वदामि सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्तिः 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 हरिः ओम्